इयं शुभा वार्ता। संचिका संख्या 39, प्रवाचकः गवीश द्विवेदी। पर्वप्रियाः भवन्ति लोकाः, प्रत्येकम् अपि पर्वणः किञ्चन आध्यात्मिकं कारणं भवति, तथैव प्रायेण तस्य कश्चन सामाजिकः सन्देशः अपि भवति, यथा अद्यतनस्य विजयादशमी पर्वणः। अस्मिन् दिने देवी शुंभ निशुंभादि दैत्यान् संभृत्य धर्मस्थापनं कृतवती, अतः अधर्मस्य पराजयं धर्मस्य विजयं च सूचयति एतत् पर्व। अधर्मः धर्मम् आक्रान्तुं निरन्तरं प्रयतते इति निरूपयन्ति अस्माकं इतिहासपुराणानि। तत्र धर्मरक्षणं निजकार्यम् इति भगवता स्वयं दर्शितम्। श्रीमद् रामायणानुसारं मर्यादा पुरुषोत्तमः श्रीरामः अधर्माचारिणं रावणं हतवान्। श्रीमद्भगवद्गीतायां श्रीकृष्णेन उद्घुष्टं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे इति। भगवद्भक्ताः वयमपि धर्मरक्षणकार्ये सर्वदा रताः भवेम, अस्माकं विजयोऽपि निश्चितः इति अस्य पर्वणः सामाजिकः सन्देशः। अद्य एव विश्वप्रसिद्धस्य हिन्दूसङ्घटनस्य राष्ट्रियस्वयंसेवकसङ्घस्य स्थापनादिनम्, अद्य एव आयुधपूजादिनम्, शुभावार्ताप्रसारणस्य अपि एकवर्षपूर्तिदिनं, क्वचित् विद्यारम्भदिनं, कुत्रचिच्च सत्रारम्भदिनम्। अद्यारब्धः सर्वोऽपि प्रकल्पः विजयभाग् भवति। मित्राणि, एतस्मिन् पर्वणि वयम् अपि आरम्भं करवाम संस्कृताध्ययनस्य। न केवलम् अध्ययनम् अस्माकं लक्ष्यं, परन्तु संस्कृतसेवाद्वारा व्यक्तिनिर्माणाय वयं संस्कृतभारतीकार्यकर्तारः प्रयतामहे। संस्कृतम् अधुना सर्वत्र तीव्रगत्या प्रसरति। एतस्मिन् कर्मणि वयं सहयोगिनः भूत्वा संस्कृतकार्यं कर्तुं, संस्कृतम् अध्येतुं, अध्यापयितुं च सङ्कल्पयामः इत्येषा संस्कृतपुरस्सरा शुभा वार्ता।